व्रतं वचेमास प्रियचत्राः स्त्रीरङ्गैस्तुस्तुवां सस्रभिः वशेव देवहिरं यदायुः ॐ सस्विना इन्द्रो वृषवाः स्वस्विन पूजा विश्ववेदाः स्वस्विनस्तारश्यो ननिस्थानयामिः स्वस्विनो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः हरि ओम नमस्ते गणपतये तुमेव प्रत्यक्षं त्वमसि तुमेव केवलं करतासि तुमेव केवलं धरतासि तुमेव केवलं वरतासि तुमेव सर्वं करविदं ब्रह्मासि ओम साक्षात् आत्मासि पितरं वश्मि सत्रं वश्मि आवत्वं पक्तारम् अशोचारम् अवधातारम् अवातारम् अवानुजानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवजोत्वातात् अवातरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वानमयस्तं श्रीमयः त्वमानन्दमयस्तं ब्रह्ममयः त्वं सच्चिदानन्दाभिधियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विद्यानमयोऽसि सर्वं जगदं तत्तो जायते सर्वं जगदं तत्त्वासि तिष्ठति सर्वं जगदं त्वयैवेश्वरि सर्वं जगदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलोमः त्वं चत्वारि वा प्रदानि त्वं गुणत्रयातीतः त्वं देयत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाचार्यस्तुतोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो जानन्ति नित्यं त्वं ब्रह्मा स्वं विष्णुस्वं रुद्रस्वं इन्द्रस्वं अग्निस्वं वायुस्वं सूर्यस्वं चन्द्रमास्वं ब्रह्मानुस्वरो गणादिः पुनरुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारापणतः अर्थेन्दुश्रीयं तारेण रुद्धम् एतद्दवमनुस्वरूपम् अकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्यामरूपम् बिन्दुरुदररूपम् नारसन्धानम् सहितासन्धि सैषा गणेशविद्या गणगऋषिः दिश्रुगायत्री छन्दः गणपति देवताः ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् एकदन्तं चतुर्हस्तं वाशमं कुशधार्यं रथं शवरं हस्ते विप्राणं मूषकध्वजं रक्तं लम्बोदरं शर्पकर्णकं रक्तवाससं रक्तकन्धानुनिताङ्गरपुष्पैः सुपूजितं भक्तानुकम्पितं देवं जगत्कारणमच्युतम् आविर्भूतं साक्षात् प्रकृतेः पुरुषात् परम् एवं ध्याययो नित्यं स योगी योगिनार्वरः नमो नारायणपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विकटनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ सहना भवतु सहनौ भुनस्तु सवीर्यं करवावहे तेजस्विनावधीतमस्तु मा विद्विषावहे ॐ शान्ति शान्ति शान्तिः मंगलमूर्ति मोरया गणपति बप्पा मोरया सिद्धिविनायक नमो नमः अष्टविनायक नमो नमः गणपति बप्पा मोरया मंगलमूर्ति मोरया गणपति बप्पा